त्वां मुरारिहृदयेश्वरीं भजे सरसिजनयने सरोजहस्ते धवलधरां शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरिप्रसीद मह्यम् दिग्दष्टिभिः कनककुम्भमुखावस्पृष्टा सर्वाहिनी मृचार्यपुल्लताङ्गी प्रातर्नमां जगतां जननीमशेष लोकादनादगुरुणीं ताद्पुत्रीं कमले कमलाक्षवल्लभे त्वं करुणा पूर्वतरङ्गितैरपाङ्गयवलोकय मामकिञ्चनानां प्रथमं पात्रमुत्कुत्रमन्ययायाः स्तुवन्ते स्तुतिपुरमो विरन्वहं त्रयीमयीं त्रिभुवनमात्रं रमां गुणादिका गुरुतरभाग्यभाजिनो भवन्ति ते पुत्रभाविताशयाः सुवर्णधारस्तोत्रं यत्शङ्कराचार्यनिर्मितं दृढन्यं यप्पडे नित्यं सा कुबेरसमो भवेत्। ॐ नमो नारायणाय। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दगडाक्षलब्धविभवब्रह्मेन्द्र गङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्न मम सद्वदा पराङ्कुशोपाशमभैति मुद्रां करैर्वहन्तीं कमलासनस्तां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयातु। ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద అఖిలాండకోటి బ్రహ్మాండ నాయక గోవింద గోవింద।